श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं सप्तपञ्चाशः सर्गः। सम्पातिं पर्वतादवतारयन् अङ्गतस्तं प्रति रामवनप्रवेशादि स्वप्रायोप्रवेशान्तमुदन्तं निवेदयति। शोकादष्ट अष्टस्वरमपि श्रुत्वा वानरयूतपाः शत्रुर्नैव तद्वाक्यं कर्मण तस्य शङ्किताः। ते प्रायमुपविष्टास्तु दृष्ट्वा गृध्रं प्लवङ्गमाः। चक्रुर्बुद्धिं तदा रौद्रां सर्वान्नो भक्षयिष्यति। सर्वथा प्रायमासीनान् यदि नो भक्षयिष्यति कृतकृत्या भविष्यामः क्षिप्रं सिद्धिमितो गताः। एतां बुद्धिं ततश्चक्रुः सर्वे ते हर्युतपाः। अवतार्य गिरे शृङ्गा गृध्रमाहाङ्गदस्तथा बभूवर्क्षरजो नाम वानरेन्द्रः प्रतापवान्। ममार्यः प्रार्थिव पक्षिन् धार्मिको तस्य चात्मजौ सुग्रीवश्चैव वाली च पुत्रौ धनबलावुभौ। लोके विश्रातकर्माभूत् राजा वाली पिता मम राजा कृत्स्नस्य जगत इक्ष्वाकूनां महारथः। रामो दाशरथि श्रीमान् प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा वैदेह्या सह भार्यया पितुर्निदेशनिरतो धर्मं पन्थानमाश्रितः। तस्य भार्या जनस्थानात् रावणेन हृता बलात् रामस्य तु पितुर्मित्रं जटायुर्नाम गृध्रराट्। ददर्श सीतां वैदेहीं ह्रियमाणां विहाय सा रावणं विरतं कृत्वा स्थापयित्वा च मैथिलीं परिश्रान्तश्च वृद्धश्च रावणेन हतोरणे एवं गृध्रो हतस्तेन रावणेन बलीयसा। संस्कृतश्चापि रामेण जगामगति उत्तमां ततो मम पितृव्येन सुग्रीवेण महात्मना। चकार राघवः सख्यं पितरं मम पित्रा निरुद्धो हि सुग्रीव सचिवैः सह। निहत्य वालिनं रामस्तस्तम् अभिषेचयत् सराज्ये स्थापितस्तेन सुग्रीवो वानरेश्वरः। राजा वानरमुख्यानां तेन प्रस्थापिता वयम् एवं राम प्रयुक्तास्तु मार्गमानस्ततस्ततः वैदेहीं नाधिगच्छामो रात्रौ सूर्यप्रभामिव। ते वयं दण्डकारण्यम् अविचित्य समाहिताः। आज्ञाना तु प्रविष्टाः स्म धरण्या विवृतं बिलं यमस्य मायाविहितम् मयस्य मायाविहितं तद्बिलं च विचिन्वतां। व्यतीतस्तत्र नो मासो यो राज्ञः समयः कृतः। ते वयं कपिराजस्य सर्वे वचनकारिणः। कृतां संस्थामतिक्रान्ता भयात् प्रायमुपासिताः। क्रुद्रे तस्मिंस्तु काकुस्ते सुग्रीवे च स लक्ष्मणे गतानामपि सर्वेषां तत्र नो नास्ति जीवितम्। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे सप्तपञ्चाशः सर्गः।